यस्तु मौसलाद् अवशेषितः तथापि रुक्मिणः पौत्रीं गौहित्रो जगृहे ततः मज्जतस्यावपत्तजस्तु मौसलात् अवशेषितः प्रतिबाहु तस्मात् सुबाहु तस्य च आत्मनः सुबाहो शान्तनेतौ शान्तसेनोभूत् शतस्येनस्तु तत्सुतः नश्येदस्मिन् पुरे जाता नश्येदस्मिन् पुरे जाता अदना अबहुप्रजाः अल्पायुषाल्पवीर्याश्च ब्रह्मण्याश्च जज्ञिरे यदुवंशप्रसूतानां पुंसां विख्यातकर्मणां सञ्जानशक्यते कर्तुम् अभिवत्सायुधैर्निव चित्रकोट्यसहस्राणाम् अष्टाशीतिशतानि च आसञ्जतु कुलाचार्यात्मानां विश्वं सञ्चानं यादवानां कः करिष्यति महात्मनां तत्रायुधानामयुधलक्ष्येण अस्ते स आहुकः देवासुराहवहदा दैतेयो दैतेया ये सतसुतारुणाः हेतोत्पन्नां निश्चेषु प्रजातिस्ता बभाजिरे तन्निग्रहाय हरिणा भुक्ता देवायुधोकुले अवतीर्णा कुलशतं तेषामेकाधिपं नृप तेषां प्रमाणं भगवान् प्रबुद्धो प्रबुद्धेनावबद्धरिः तेषामुपत्तिनस्तस्य बभृतुः सर्वयादवाः शय्यासनादनादागक्रीडास्नानादिकर्मसु न विदुः सन्तमात्मानं कृष्णचेतसः ईप्तं चक्रे नवोनं यदि अदन्यदुः स्वस्तिरत्पादशौ सस्परित्पादशौचं विद्विद्दिग्धास्वरूपं ययुदजितपदा श्रीयदत्ते अन्ययत्नः इन्नामङ्गलघ्नं इन्नामा अमङ्गलघ्नं सुधमदगदितं यत्तु लोकोत्तरधर्मः कृष्णस्यैदन्नचित्रं कृतिवर्णहरणं कालचक्रायुधस्य जयति जननिवासो देवकी जन्मवादो यदुवरपरिषत्स्वैर्दोर्भिरस्यन्नधर्मं स्थिरजलविजिनग्नः सुस्मितश्रीमुखेन व्रजपुरपरिधानां वर्धयन् कामदेवम् इत्थं परस्सलिलपद्मनिरक्षयात् लीलातनोः तदनुरूपविडम्बनानि कर्माणि कर्मकषणानि यदुत्तमस्य सूर्यादमुष्यपदयोः अनुवृत्तिमिच्छन् इत्थं परस्सलिलपद्मनिरक्षयात् लीलातनोः तदनुरूपविडम्बनानि कर्माणि कर्मकषणानि यदुत्तमस्य सूर्यादमुष्यपदयोः अनुवृत्तिमिच्छन् मध्यस्थयानुभवं वेदिकया मुकुन्द श्रीमत्कदाश्रवणकीर्तनचिन्तयैः श्रद्धामधुस्तरविधान्तजवापमर्घं रामाध्वनं गिरिविशोभि निरुध्यदात्ताः मत्यः तयानुभवमेदितया मुकुन्द श्रीमत्कदाश्रवणकीर्तनचिन्तयैः श्रद्धामधुस्तरविधान्तजवापमर्घं रामाध्वनं गिरिविशोभि निरुध्यदात्ताः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशादित्यां परमहंस्यां संविदायां दशमस्कन्धे उत्तरार्धे श्रीकृष्णचरितानुवर्णनं नाम नवतितमोऽध्यायः समाप्तोऽयं दशमस्कन्ध उत्तरार्धः। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय।